आशातिका कृमय इव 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 ततः पूजन्ते वासवैः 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 अपैतं मृत्युञ्जयति अपैतं मृत्युञ्जयति अपैतं मृत्युञ्जयति अपैतं मृत्युञ्जयति अपैतं मृत्युञ्जयति य एवं वेद सकलवैवं विद्ब्राह्मणः सकलवैवं विद्ब्राह्मणः सकलवैवं विद्ब्राह्मणः सकलवैवं विद्ब्राह्मणः सकलवैवं विद्ब्राह्मणः दीर्घश्रुतमो भवति दीर्घश्रुतमो भवति दीर्घश्रुतमो भवति दीर्घश्रुतमो भवति दीर्घश्रुतमो भवति कष्टपश्चातिधिश्चिद्धगमनश्चिद्धागमनः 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 तस्यैषा भवति तस्यैषा भवति तस्यैषा भवति तस्यैषा भवति तस्यैषा भवति आयुष्मिन् सप्तवासवाः आयुष्मिन् सप्तवासवाः आयुष्मिन् सप्तवासवाः आयुष्मिन् सप्तवासवाः आयुष्मिन् सप्तवासवाः रोहन्ति पूर्व्यारुहः रोहन्ति पूर्व्यारुहः रोहन्ति पूर्व्यारुहः रोहन्ति पूर्व्यारुहः रोहन्ति पूर्व्यारुहः